ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र तद्धितेष्वपि शैषिकप्रकरणस्य 38 पाठः अन्तिमः पाठः प्रवृत्तः। तस्मिन् 38 पाठे तत्र सर्वादौ वयं छन्दोगौक्थिकयाज्ञिकबहुर्जटान्यः इति सूत्रगतं विचारं कृतवन्तः। तत्र चरणाद्धर्माम्नाययोः इति अर्थे प्रकृते प्रत्ययः भवति इति कृत्वा तत्साहचर्यात् नटशब्दादपि तयोरेव अर्थयोः ञ इति प्रत्ययः भवति। अतः नाट्यमिति सिद्ध्यति। तत्र च नटस्य अचरणत्वात् तत्र धर्माम्नाययोः कथं प्रत्ययः ञ इति प्रत्ययः स्यात्, ञ इति ञ इति प्रत्ययः स्यात् इति शङ्का कृता आसीत्। तस्य च एवं निरासः कृतः तस्याः शङ्कायाः। तदुत्तरं न दण्डमाणवान्ते वासिषु इति सूत्रं पठितं। तत्र तदेव गोत्रवाचकात् शब्दात् दण्डमाण तत्र दण्डमाणवार्थे अन्तेवास्यर्थे च गम्यमाने तस्येदमित्यस्मिन् अर्थे मुञ् इति प्रत्ययो न भवति इति पठितं। दण्डप्रधानाः माणवाः दण्डमाणवाः तेषु शिष्येषु च मुञ् न स्यात् इति तस्य अर्थः। दाक्षाः दण्डमाणवाः शिष्याः वा इति तत्र औत्सर्गिक अणा एव रूपसिद्धिः कृता दाक्षाः इति। ततः परं रैवतिकादिभ्यश्चः इति सूत्रम् अपि अस्माभिः पठितं। तत्र तस्येदम् इत्यस्मिन्नेव अर्थे रैवतिकादिगणे पठितेभ्यः शब्देभ्यः छ प्रत्ययो भवति, मुञः सह अपवादो भवति इति तत्र पठितं। रैवतिकीयम् इति रूपं साधितं, बैजवापीयम् इति च रूपं साधितम्। अस्मिन् गणे पठिताः शब्दाः अपि सकृद्दृष्टाः। ततः कौपिञ्जलहास्तिपदादणम् इति सूत्रमपि पठितं। तत्र कौपिञ्जलिशब्दात् हास्तिपदिशब्दात् च अणप्रत्ययः भवति इति। प्रकृते च कुपिञ्जलस्य अपत्यमित्यस्मिन् अर्थे अण अत्रैव निपातनात् सिद्ध्यति, इयं प्रबाध्य इत्यपि सिद्धान्तः पठितः। तदन्तात् पुनः अण भवति, कौपिञ्जलः हास्तिपदः इति रूपद्वयम् अत्र साधितं। गोत्रमुञः अयम् अपवादः भवति इत्यपि अस्माभिः पठितं। ततः आथर्वणिकस्येकलोपश्च इति अन्तिमं सूत्रम् अस्य प्रकरणस्य तत्र पठितम्। आधर्वणिकशब्दात् अणप्रत्ययः भवति, तस्य इक इत्यस्य लोपः अपि भवति, अणप्रत्ययश्च तस्येदमित्यस्मिन् अर्थे भवति। आधर्वणिकस्य अयम् आधर्वणो धर्मः आम्नायो वा इति रूपं तत्र साधितं। ततश्च चरणाद् वुञोपवादः अयं भवति इत्यपि उक्तम्। खलु नाम गोत्रचरणाद् वुञ् इति वुञ् अत्र प्राप्तः भवति, तं प्रबाध्य अयम् अण अत्र विधीयते इत्येवञ्च 38 पाठः अयं तद्धितेषु शैषिकप्रकरणस्य अन्तिमः पाठः प्रवृत्तः। मित्राणि, तदधुना अग्रिमं प्रकरणम् आरब्धं भवति।
तच्च इदम् अथ तद्धितेषु प्राग्दीव्यतीयप्रकरणम् इति भवति। प्रकृते किमर्थम् अस्य प्रकरणस्य प्राग्दीव्यतीयप्रकरणम् इति नामास्ति उच्यमानम्, तत् किञ्चिदत्र वयं विचारयामः। पश्यन्तु, औत्सर्गिकः यः अण् अस्माभिः आरब्धः वर्तते, प्राग्दीव्यतोण्, तस्य तेन दीव्यते खनति चैति चितम् इति चतुर्थाध्यायस्य चतुर्थपादस्य 83तमात् सूत्रात् पूर्वम् अधिकारः भवति इति वयं जानीमः। अतः वस्तुतः अत्र इतः पूर्वम् अस्माभिः यानि प्रकरणानि पठितानि तानि अपि वस्तुतः प्राग्दीव्यतीयानि प्रकरणानि एव। यथा अपत्याधिकारः, रक्ताद्यर्थकप्रकरणं, चातुरर्थिकप्रकरणं, शैषिकप्रकरणं च, तानि अपि प्राग्दीव्यतीयानि एव खलु। यतः तेन दीव्यते खनति चेति चितम् इत्यतः पूर्वं तानि भवन्ति। तथापि तेषु प्रकरणेषु विशिष्टार्थं पृथक् कृत्वा वा अपत्यार्थकं विचारम् एकत्रैव कृतवान्। रक्ताद्यर्थकप्रकरणे तेन रक्तं रागात् इत्यादीन् कांश्चन अर्थान् स्थापितवान्। चातुरर्थिकप्रकरणे तु चतुरः अर्थान् आदाय विशेषेण विचारः कृतः। शैक्षिके च प्रकरणे अस्माभिः बहुविधाः अर्थाः तत्र दृष्टाः। एवं खलु। तर्हि तान् अर्थान् विहाय अधुना अन्ये केचन अर्थाः ये अवशिष्टाः वर्तन्ते, तत्र विशिष्य विकारार्थे ये प्रत्ययाः भवन्ति तान् प्रत्ययान् अत्र सङ्कलय्य अधुना कथयन् अस्ति तत्र ग्रन्थकारः। एवं किल। यद्यपि शैषिकप्रकरणवत् अथवा तत्र तन्नाम अपत्याधिकारप्रकरणवत् तु तावद्दीर्घं तु इदं प्रकरणं न भवति, तथापि अत्र केचन विशिष्टाः विचाराः सन्ति एव। तेन दीव्यते खनति चेति चितम् इत्यस्य सूत्रसङ्ख्या चतुर्थाध्यायस्य चतुर्थपादस्य 2 सूत्रं भवति। सत्यं मया पूर्वं सङ्ख्या किञ्चित् असङ्गता उक्ता, तां किञ्चित् भवन्तः परिष्कुर्युः। ततः नाम प्रकृतप्रकरणे विकारार्थकप्रत्ययाः वक्ष्यन्ते। अतः एव वयं व्याख्यातारं पश्यामः। सः किं कथयति पश्यन्तु। अथ विकारार्थप्रत्ययाः निरूप्यन्ते। इतः परं विकारार्थप्रत्ययानां तत्र निरूपणं करिष्यते इति उच्यते। एवं खलु। अतः अस्मिन् प्रकरणे ते विकारार्थकप्रत्ययाः अपि अन्तर्भविष्यन्ति। पश्यन्तु, प्रथममेव सूत्रम् अत्र वर्तते चतुर्थाध्यायस्य तृतीयपादस्य 34,100 सूत्रम्। एवं खलु। प्राक्तनप्रकरणस्य अन्ते आधर्वणिकस्येकलोपश्च एवम् आधर्वणिकस्येकलोपश्च इत्यत्र 33,100 सूत्रम् अस्माभिः दृष्टम्। एवं खलु। अर्थात् ततः अग्रिममेव सूत्रमिदं वर्तते। अपि च अस्य पादान्तं यावत् क्व कंसीयपरशव्ययोर्यञौ लुक्च इति सूत्रं यावत्
अस्य प्रकरणस्यापि नाम इदं प्रकरणम् अपि तत्र वर्तते, नाम विकारार्थकप्रत्ययाः अपि तत्र सन्ति, अपि च अस्य पादस्यापि परिसमाप्तिः भविष्यति। सम्यक्। ततः तत्र प्राग् वहतीयाधिकारः आरब्धः भविष्यति। किञ्च तेन दीव्यति घनति जयति जितम् इति सूत्रमपि अस्माभिः अचिरेण अग्रिमे प्रकरणे एव तत्र पठिष्यते। तेन दीव्यति घनति जयति जितम् अर्थात् प्राग्दीव्यतीय प्रत्ययानाम् अथवा प्राग्दीव्यतोण् इति यः प्रथमः महा उत्सर्गः यः वर्तते, तस्य उत्सर्गस्य कश्चन एव भागः अवशिष्टः वर्तते, अधिकः भागः न वर्तते। एतत् प्रकरणसमाप्तेः परं प्रायशः प्राग्दीव्यतीयप्रकरणस्य अत्र पूर्णतया परिसमाप्तिः भविष्यति। सम्यक्। अतः विकारार्थकप्रकरणम्, अत्र विकारार्थकप्रत्ययाः चर्चिताः वर्तन्ते इति कृत्वा विकारार्थकप्रत्ययविश्लेषकम् अथवा विकारार्थकप्रत्ययाभिधायकम् इदं प्रकरणम् अस्ति इत्यपि वयं वक्तुं शक्नुमः। तथापि ग्रन्थकारेण प्राग्दीव्यतीयप्रकरणम् इति अस्य नामकरणं कृतं वर्तते इति। तेन दीव्यति घनति जयति जितम् इति सूत्रे दीव्यति इति श्रूयते खलु, अतः तदेव सूत्रम् अत्र गृह्यते। ततः पूर्वं ये अर्थाः इतः आरभ्य परिगणिताः वर्तन्ते ते अत्र उच्यमानाः वर्तन्ते। नाम प्राग्दीव्यतीयप्रकरणस्य अन्तिमः कश्चन एषः भागः इति वयं वक्तुं शक्नुमः। अपि च तस्यापत्यम् इत्यतः नाम अपत्याधिकारादारभ्य तावत्पर्यन्तं यत् पठितं तदपि प्राग्दीव्यतीयप्रकरणम् एव। तथापि प्रकृते विकारार्थकप्रत्ययानां पृथगेव अत्र शेषत्वेन तत्र परिगणनं कृतवान् अस्ति ग्रन्थकारः। अस्तु इति प्रकरणस्य ईषद् अस्य परिचयः अत्र उपस्थापितः। वयम् अग्रिमं नाम अस्य प्रकरणस्य प्रथमं सूत्रम् इदानीं पठामः। सूत्रं वर्तते तस्य विकारः इति। तस्य इति तच्छब्दस्य षष्ठीविभक्तेः एकवचनान्तं रूपं भवति। विकारः इति प्रथमान्तं भवति। प्रकृतसूत्रं प्रति तद्धिताः प्रातिपदिकात् प्रत्ययः परश्च प्राग्दीव्यतोण् समर्थानां प्रथमाद्वा एतानि सर्वाणि अपि सूत्राणि लभ्यन्ते। नाम एतेषाम् अनुवर्तनम् अत्र भवति। प्रकृते सूत्रार्थः स्पष्टः एव इति कृत्वा मूले सूत्रार्थः नोक्तः। तस्य विकारः इत्यस्मिन् अर्थे षष्ठ्यन्तात् प्रातिपदिकात् तत्र अण इति प्रत्ययः भवति इति। औत्सर्गिकः अण। कुतः सः अण लभ्यते? प्राग्दीव्यतोण् इति सूत्रसामर्थ्यात् इति अधिकारसामर्थ्यात् इति महोत्सर्गारम्भसामर्थ्यात् सः अण अत्र लभ्यते। सम्यक्। एवञ्च तत्र अणि सति तानि तानि रूपाणि अग्रे अस्माभिः साधयिष्यन्ते इति सूत्रस्य अर्थः। व्याख्याता किं कथयति तत् पश्यामः। एवञ्च अनेन सूत्रेण एव प्राग्दीव्यतीयप्रकरणस्यास्य प्रथमः एषः पाठः आरब्धः भवति इत्यपि अस्माभिः बुद्धौ तत्र स्थापनीयं भवतु। व्याख्याता अग्रे कथयति विक्रियते इति विकारः। विकारशब्दस्य परिचयं कारयन् अस्ति। एवं किल। विक्रियते इति विकारः कर्मणि घञ् नाम वि उपसर्गपूर्वक वि इत्युपसर्गपूर्वकात् कृ इति धातोः कर्मणि घञ् प्रत्यये सति विकारशब्दः सिद्धो भवति। कर्मणि घञ् विधानं तु अग्रे कृत्सु ज्ञास्यते। कृदन्तप्रकरणे अस्माभिः पठिष्यते। अग्रे तत्र उच्यते
प्रकृतेः अवस्थान्तरात्मिकां विक्रियां प्राप्तः इत्यर्थः। विकारशब्दस्य इतोपि विवरणं कुर्वन् कथयति। नाम प्रकृतिः या वर्तते तस्याः प्रकृतेः अवस्थान्तरात्मिकां विक्रियाम्, अवस्थान्तरात्मिकां नाम भिन्ना या अवस्था वर्तते, पूर्वं सा प्रकृतिः कस्मिंश्चित् भिन्ने रूपे आसीत्, इदानीं विकारं यदा प्राप्तवती तदा भिन्नं रूपं प्राप्तवती, भिन्नाम् अवस्थां प्राप्तवती, अतः तादृश अवस्थान्तरात्मिकां विक्रियां प्राप्तः यः भवति सः विकारः भवति इति। ततः सूत्रार्थं कथयति। सूत्रार्थदर्शनादपि पूर्वं विकारशब्दस्य इतोपि सरलैः शब्दैः अहं स्पष्टीकरणं करोमि। यथा वृक्षः भवति, वृक्षः वृक्षत्वेन अस्ति इति तस्य प्रकृतिः। यदा सः वृक्षः शुष्कः भवति तस्य कर्तनं कुर्मः, कर्तनं कृत्वा तस्य काष्ठस्य वयं बहुविधरूपाणि बहुविधवस्तूनि निर्मामः, एवं खलु। तस्य पात्राणि निर्मीयन्ते, शय्याः पर्यङ्काः निर्मीयन्ते, भवनानि निर्मीयन्ते। तर्हि चिन्तयन्तु, एकस्मात् वृक्षात्, एकस्य वृक्षस्य काष्ठात् अस्माभिः भवनं निर्मितं, तर्हि तद्भवनं विकारः वर्तते, विकृतिः सा। प्रकृतिः का? प्रकृतिः तु वृक्षः, प्रकृत्या स्वाभाव्येन यद्भवति सा प्रकृतिः। अस्मदादिभिः तत्र कृतं परिवर्तनम् अथवा जनितम् अवस्थान्तरं किमपि, सा विकृतिः भवति, स एव विकारः। एवमेव पृथिव्यां स्वाभाव्येन लभ्यते किं? सुवर्णं। वयं ततः तस्य चयनं कुर्मः, चित्वा तस्य सुवर्णस्य आभूषणानि, आभरणानि इत्यादिकं निर्मामः। तर्हि प्रकृत्यावस्थायां स्वाभाव्येन विद्यमानं सुवर्णं प्रकृतिः, अस्माभिः आभूषणादिना तस्य यत् परिवर्तनं कृतं सा विकृतिः इति उच्यते। अतः तादृशविकारार्थे एव तस्य विकारः इत्यस्मिन् अर्थे एव षष्ठ्यन्तात्। षष्ठ्यन्तात् कुतः? समर्थानां प्रथमाद्वा इत्यस्य प्रकृते अनुवर्तनम् अस्ति, अतः षष्ठ्यन्तात्। एवं खलु। षष्ठ्यन्तात् विकारार्थे एते प्रत्ययाः भवन्ति इत्यर्थः। सम्यक्। ततः तत्र सूत्रार्थं कथयन्नस्ति व्याख्याता। पश्यन्तु, विकारः इत्यर्थे षष्ठ्यन्तात् अणादयः, आदयः नाम विशिष्टाभ्यः प्रकृतिभ्यः विशिष्टाः प्रत्ययाः अग्रे कथयेयुः। नाम षष्ठ्यन्ताभ्यः प्रकृतिभ्यः अन्येपि प्रत्ययाः अग्रे उच्चेरन्, अतः आदिशब्देन तेपि ग्राह्याः। औत्सर्गिकः अण तु अस्ति एव, एवं खलु। तर्हि किं कथयति? विकारः इत्यर्थे षष्ठ्यन्तात् अणादयः साधारणाः वक्ष्यमाणाश्च वैशेषिकाः यथा विहितं स्युरित्यर्थः। नाम वक्ष्यमाणः ये प्रत्ययः साधारणाः वैशेषिकाश्च, नाम साधारणः नाम साधारणः औत्सर्गिकः अण, विशेषः विशेषेण ये विहितः ते वैशेषिकाः। तादृशाः वैशेषिकाः नाम यथा अग्रे तत्र मयट् इति आगमिष्यति, ऐन् इति आगमिष्यति, तादृशाः विशिष्टाः प्रत्ययाः अत्र भवन्ति। नाम अयम् अर्थविधाय अयम् अर्थः वर्तते। कः? तस्य विकारः। अर्थविधायकम् इदं च सूत्रं वर्तते, तस्य विकारः इति। एवं खलु। ततः अग्रे उच्यते, अग्रे प्रकृते वार्तिकं वर्तते, अस्माभिः रूपं साधनीयं वर्तते, आश्मः इति।
ततः पूर्वं वार्तिकम् एकं पठ्यते यस्य प्रयोगः आश्म इति प्रयोगे भविष्यति। किं तद् वार्तिकम् इति चेत् अश्मनो विकारे टिलोपो वक्तव्यः इति। अश्मनः षष्ठीविभक्तेः एकवचनं भवति। अश्मन् इति नकारान्तम् अत्र रूपं भवति। विकारे विकारे इति सप्तम्यन्तं वर्तते। टिलोपः टेर्लोपः टिलोपः प्रथमान्तमिदं पदं भवति। वक्तव्यः वक्तव्यः इत्यपि प्रथमान्तमेव भवति। ततः प्रकृते अश्मनः इति वार्तिकस्य अर्थः कः? व्याख्यातारं पश्यन्तु। विकारार्थप्रत्यये परे नाम विकारार्थकः प्रत्ययः यदा परतः भवति तदा अश्मन् शब्दस्य टिलोपः वक्तव्यः इत्यर्थः। नाम यः अश्मन् शब्दः वर्तते तस्य टेर् लोपः वक्तव्यः। अश्मन् इत्यत्र टिभागः कः? अन् इति अस्ति, तस्य लोपो भवति इत्यर्थः। कथयति? अन् इति प्रकृतिभावापवादः। पूर्वं सूत्रं पठितं खलु अस्माभिः। अन् तस्य प्रकृतिभावस्य अथवा तस्य प्रकृतिभावविधानस्य अयं तत्र अपवादो भवति इति। एवं किल? नाम अयं टिलोपः इत्यर्थः। कथयति? आश्म इति मूले उच्यते अश्मनो विकारः आश्मः। तदेव अश्मा नाम पाषाणः। कथयति? तर्हि तत्र अश्मनः विकारः इति विग्रहे तस्य विकारः इत्यनेन अण औत्सर्गिकः अण अश्मन् अण अणित्वात् आदिवृद्धिः आश्मन् कथयति? अणि टिलोपे नाम अणि सति तत्र टिलोपः भवति, टिलोपे इदं रूपम् इति। नाम अश्मन् इत्यत्र यः अन् वर्तते तस्य लोपः भवति। आश्म आश्म खलु सुप्रत्ययः सस्य ऋत्विसर्गसति आश्मः इति रूपं सिद्धं भवति। अग्रे कथयति? एवं चर्मणो विकारः चार्मः कोशः इति। वा न वा? परन्तु चर्मणो विकारः चार्मणः कोशः इत्यत्र कथयति? अग्रे कथयन् अस्ति। तत्र टिलोपस्य उपायम् अपि कथयन् अस्ति। कथयति? चर्मणः कोशे इत्युपसंख्यानात् टिलोपः। चर्मणः कोशे इति उपसंख्यानात् नाम एवं रीत्या तत् परिगणनात् नाम कोशार्थः यदा गम्यमानः भवति तदा तत्र चर्मन् इति शब्दस्य टेर् लोपः वक्तव्यः इति अर्थः। इदं प्रायः वार्तिकं। किं? चर्मणः कोशे नाम कोशार्थे गम्यमाने अणिपरतः चर्मन् शब्दस्य टिलोपः वक्तव्यः। अन् इत्यस्य तत्र टेः प्रकृतिभावः न भवति, तस्य लोपः भवत्येव। अतः चार्मः कोशः चर्मन् इत्यत्र अन् इत्यस्य लोपो भवति, अणिपरतः आदिवृद्ध्यादिकं विधाय चार्मः इति रूपं सिद्धं भवति। एवं खलु? अग्रे कथयति? भास्मन इति मूले पश्यन्तु। भास्मनः इत्यस्य खलु भस्मनो विकारः इत्यर्थः। एवं खलु? काष्ठानि अथवा विविधानि वस्तूनि प्रज्वाल्य ततः अनन्तरं ईषत् नीलवर्णीयः पदार्थविशेषः अथवा ईषत् श्वेतवर्णीयः पदार्थविशेषः चूर्णपदार्थविशेषः यः अवशिष्टः भवति सः तद् भस्म इत्युच्यते किल? भस्म भस्मनि भस्मानि एवं रीत्या रूपाणि भवन्ति। तादृशस्य भस्मनः विकारः भास्मनः इति भवति।
कथयति अणि नाम तस्य विकारः इत्यनेन अण् इति प्रत्ययः भवति। अणि अन् इति प्रकृतिभावान् नटिलोपः, अन् इत्यनेन प्रकृतिभावः क्रियते, अतः नस्तद्धिते इत्यनेन तत्र टेर् लोपः न भवति। अतः अन् तथैव तिष्ठति। अतः आदिवृद्धिः भवति भास्मन् भास्मना सुप्रत्ययः सस्य विसर्गते भास्मनः इति रूपं तत्र भवति सिद्धं। सम्यक्। एवमेव मार्तिकः इति प्रयोगान्तरं तत्र दृश्यते मूले। तत्र कथं विग्रहः इति चेत् मृत्तिकायाः विकारः इति। तर्हि मृत्तिकायाः विकारः इत्यस्मिन् अर्थः मृत्तिका इति शब्दात् अण् औत्सर्गिकः अण्, एवं खलु। आदिवृद्धिः मकारोत्तरवर्ती यः ऋकारः तस्य स्थाने आर् इति वृद्धिः मार्तिका तदनन्तरं ककारोत्तरवर्ती यः आकारः वर्तते तस्य लोपः भवति मार्तिक् मार्तिका सुप्रत्ययः सस्य रुत्विसर्गति मार्तिकः इति रूपं तत्र सिद्धं भवति। सम्यक्। मार्तिकः इति रूपम् अग्रे कथयति। अत्र अपि च यानि उदाहरणानि साधितानि तेषाम् अर्थः अपि अस्माभिः कः ज्ञातव्यः तदपि स्पष्टं खलु। नाम तस्य विकारः इति सत्यं, परन्तु तस्य विकारत्वेन किम् इति चेत् अश्मनः विकारः आश्मः, कश्चन विग्रहः, काचित् मूर्तिः, गृहं वा भवितुम् अर्हति, एवं खलु। एवं भस्मना किमपि भस्मनः कश्चन विकारः यदि अस्ति, एवं खलु। नाम भस्मना किमपि निर्मितम् अथवा भस्मना विकारं समवाप्य नाम भस्म प्रकृतेः विकारविशेषं समवाप्य किञ्चन रूपं यदि लब्धं वर्तते तर्हि तदपि भास्मनः इति भवितुम् अर्हति। एवमेव मृत्तिकया निर्मितं किमपि गृहं वा विग्रहो वा अथवा यत्किमपि वस्तु तद् सः मार्तिकः अथवा मार्तिकम् इति वक्तुं शक्यते इति। सम्यक्। अग्रे कथ्यते अत्र प्राणिरजतादिभ्यो सूत्रमग्रे पठिष्यते अचिरेण। ओरञ् इत्यपि सूत्रमग्रे पठिष्यते अचिरेण। अनुदात्तादेश्च इत्यपि सूत्रं पठिष्यते अग्रे अचिरेण। इत्यादि वक्ष्यमाणापवादविषयभिन्नम् उदाहरणं। नाम तत्र यः विषयः वक्ष्यते अपवादत्वेन तदपवादात् भिन्नम् उदाहरणम् एव प्रकृते प्रदत्तं वर्तते। किम्? आश्मः, भास्मनः, मार्तिकः इति। नाम येषु प्रयोगेषु एते अपवादाः के? प्राणिरजतादिभ्यो ओरिङ् अनुदात्तादेश्च एते अपवादाः अत्र नोपतिष्ठन्ते। अतः औत्सर्गिकेन अणा एव इमानि उदाहरणानि सिद्ध्यन्ति इत्यर्थः, एवं खलु। अग्रे कथयति तत्र अश्मन्, भस्मन्, चर्मन् इति त्रयं मनिन प्रत्ययान्तं नित्स्वरेण आद्युदात्तम्, एवं खलु। अस्मन् इति शब्दः, भस्मन् इति एवम् अस्मन् इति न अश्मन् इति शब्दः, भस्मन् इति शब्दः, अपि च चर्मन् इति शब्दः इति त्रयं, नाम एते त्रयः शब्दाः मनिन् प्रत्ययान्तम् इति त्रयं मनिन प्रत्ययान्तं वर्तते। मनिन् प्रत्ययः नित् वर्तते, एवं खलु। नित् च यः वर्तते तस्य नित्यादिर्नित्यम् इत्यनेन नित् स्वरेण आद्युदात्तत्वं भवति, आद्युदात्तत्वम्, एवं खलु। अतः अनुदात्तादेश्च इत्यादि विधीनां तत्र प्रवृत्तिः भवितुं नार्हति, नाम अयः प्रवृत्तिः भवितुं नार्हति। औत्सर्गिकस्य अण एव तत्र प्रवृत्तिः भवति इति। ततः कथयति मृत्तिकाशब्दोऽपि मृदस्तिकन् इति तिकन्नन्तः। मृत्तिकाशब्दः मृच्छब्दात् तत्र तिकन् प्रत्ययः भवति। कथ्यते नित्स्वरेण आद्युदात्तः, नाम नित्स्वरेण तस्य आद्युदात्तत्वं वर्तते, आद्युदात्तः सः शब्दः भवति। अतः अनुदात्तस्वरम् अथवा अनुदात्तशब्दविशेषमाश्रित्य ये एते विधयः प्रवर्तन्ते के
ओरिङ् अनुदात्तादेश्च अथवा प्राणिरतादिभ्यो एते विधयः एषु न भवन्ति तेभ्यः नाम तेभ्यः त्रिभ्यः अपवादेभ्यः भिन्नानि इमानि उदाहरणानि अत्र विचिन्त्य ग्रन्थकारेण औत्सर्गिकस्य अणः तस्य विकारः इत्यस्मिन् अर्थे प्रदत्तानि वर्तन्ते इति। सम्यक्। इति यद्यपि सद्यः अत्र उक्तं विशेषः तु रजतादिभ्यो ओरिङ् अनुदात्तादेश्च इत्यादीन् सूत्रान् पठित्वा भवन्तः पुनः एकदा यदि एताः पङ्क्तीः प्रति दृष्टिं करिष्यन्ति तदा इतोपि भवतां स्फुटता भविष्यति। सद्यः एतत् सूत्रविषये एतावानेव विशेषः अत्र भवति। इदानीं वयम् अग्रिमं सूत्रम् आदाय विचारं कुर्मः। अवयवे च प्राण्यौषधिवृक्षेभ्यः इति भवति तत्र अग्रिमं सूत्रं। सूत्रस्य पदपरिचयम् आदौ प्राप्नुमः। अवयवे इति सप्तम्यन्तं तत्र रूपं भवति। सप्तमी विभक्तेः एकवचनान्तं भवति। च इति अव्ययपदं भवति। प्राण्यौषधिवृक्षेभ्यः इति पञ्चमी विभक्तेः बहुवचनान्तं रूपं भवति। प्राण्यौषधिवृक्षेभ्यः इत्यस्य विग्रहः कर्तव्यः। प्राणिनश्च औषधयश्च वृक्षाश्च प्राण्यौषधिवृक्षाः तेभ्यः प्राण्यौषधिवृक्षेभ्यः इतरेतरयोगद्वन्द्वः अत्र समासः भवति। ततश्च प्रकृते किं किम् अनुवर्तते तद्द्रष्टव्यं। तस्य विकारः इत्यनुवर्तते तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च प्राग्दीप्यतोण् समर्थानां प्रथमाद्वा इति एते अत्र अनुवर्तन्ते। तत्र मूले उच्यते चाद्विकारे एवं खलु। नाम अवयवार्थोऽपि अत्र भवति। इतः अग्रे अवयवार्थः अपि आरभ्यते अथवा सद्यः प्रकृते अवयवार्थोऽपि तस्य अवयवः इत्यपि अर्थः भविष्यति, तस्य विकारः इत्यपि अर्थः भविष्यति। अर्थद्वयं पुरस्कृत्य अस्माभिः अग्रे चिन्तनं कर्तव्यं वर्तते। एवं खलु। तर्हि तत्र उच्यते व्याख्यातारं पश्यामः। प्राणिवाचिनः औषधिवाचिनः वृक्षवाचिनश्च षष्ठ्यन्तेभ्यः एते सर्वेपि षष्ठ्यन्ताः एव अपेक्षिताः। कुतः तस्य विकारः इत्यतः तस्य इत्यपि अनुवर्तते। समर्थानां प्रथमाद्वा इति नियमेन षष्ठ्यन्तात् प्रत्ययाः अत्र भविष्यन्ति। एवं खलु। कथयति अग्रे षष्ठ्यन्तेभ्यः अवयवे विकारे च। नाम अर्थद्वयमत्र अस्त्येव उक्तमेव खलु। अणादयः साधारणाः उक्ताः वक्ष्यमाणाश्च प्रत्ययाः यथा विहितं स्युः। नाम अणादयः औत्सर्गिकाः साधारणः नाम औत्सर्गिकः साधारणः यः प्रत्ययः उक्तः सः अथवा साधारणः ये उक्ताः ते वक्ष्यमाणाश्च नाम विशिष्टाभ्यः प्रकृतिभ्यः विशिष्टाः प्रत्ययाः ये वक्ष्यन्ते ते च यथा विहितं नाम यथा योग्यं स्युः भवन्ति इत्यर्थः। अन्येभ्यस्तु विकारमात्रे इत्यर्थः इत्युच्यते। नाम अन्येभ्यः नाम केभ्यः ये प्राणिवाचिनः न सन्ति, औषधिवाचिनः न सन्ति, वृक्षवाचिनश्च ये न सन्ति, एतद्भिन्नाः अन्ये ये सन्ति तेभ्यस्तु विकारमात्रे एव प्रत्ययो भवति इत्यर्थः। एभ्यस्तु अवयवार्थे नाम तस्य अवयवः इत्यस्मिन्नपि अर्थे तस्य अवयवः इत्यस्मिन्नापि च अर्थे अर्थद्वये अपि अत्र प्रत्ययो भवति इति। सम्यक्। तत्र कथयति प्राणिन उदाहरति। प्राणिवाचकात् उदाहरति। किं मायूर इति मूरे
पश्यन्तु तस्य विग्रहः कथं कृतः पश्यन्तु। मयूरस्य अवयवः विकारः वा मायूरः। मयूरस्य अवयवः कः? पक्षः भवति खलु, यद्बलेन सः नृत्यति अथवा डयते। अतः मयूरस्य अवयवः विकारो वा मायूरः इति। मयूर इति शब्दात् तत्र औत्सर्गिकः अण् प्रत्ययः भवति। मयूर अण्। अन्यत् कार्यं वयं जानीमः। आदिवृद्धिः अलोपः मायूर् अमायूर सुप्रत्ययः सस्य ऋत्विसर्गति मायूरः इति सिद्ध्यति। एवं खलु। अग्रे किञ्चित् कथयति। किं कथयति व्याख्याता इति चेत् तत्र लघावन्ते इति मयूरशब्दः मध्योदात्तः। एवं खलु। तत्सूत्रम् अस्माभिः पूर्वं पठितमासीत्, भवन्तः स्मरेयुः स्त्रीप्रत्ययप्रकरणे क्वचित्। फिट् सूत्रं किं? लघावन्ते द्वयोश्च बह्वशो गुरुः इति। तत्र तत्सूत्रं पठितमासीत् इति। यद्यपि मूले तु अग्रे पठिष्यते, परन्तु तत्र स्मृतं तत्सूत्रं। प्रायः जातेरस्त्रीविषयादयो पदः नैव वर्णादनुदात्तातो धात्वनः इत्यत्र क्वचित् पठितमिति स्मरामि। भवतु। कथयति इति मयूरशब्दः मध्योदात्तः। मध्योदात्तः मयूरशब्दः प्रकृते वर्तते। ततः प्राणिरतादिभ्यो इत्यञ् नाम प्रकृते प्राणिरजतादिभ्यो इत्यनेन ऐ प्रत्ययः भवति इति एषः कथयति। परन्तु आम् सत्यं सत्यं तेनैव अत्र मया पूर्वम् औत्सर्गिकः अण् खलु उक्तः। सः न प्राणिरतादिभ्यो इति अग्रे वक्ष्यते। तस्य कृते नाम एतादृशाः शब्दाः नाम तदेव मध्योदात्तः शब्दः अपेक्षितः भवति, अथवा आद्युदात्तः वा इति। तद् अग्रे तस्य सूत्रस्य पठनसमये एव स्पष्टता भविष्यति। एवं खलु। तत्सूत्रम् अग्रे पठिष्यते। प्राणिरजतादिभ्यो कौमुद्यां कुत्र पठितं सूत्रमिदम्? आम्, अस्मिन्नेव प्रकरणे पठितं। प्राणिवाचकेभ्यः रजतादिगणपठितेभ्यः शब्देभ्यः तस्य अवयवः तस्य विकारः इत्यस्मिन् अर्थे ऐ प्रत्ययः भवति इति अग्रे पठिष्यते। अस्मिन्नेव प्रकरणे पठिष्यते। अतः औत्सर्गिकः अण् अत्र ऐ एव वर्तते। नाम मध्योदात्तत्वम् अस्य वर्तते, अतः तेन सूत्रेण ऐ अत्र सम्भवति। कुतः मध्योदात्तत्वमपि तत्र अपेक्षितं? तद् गच्छता कालेन अग्रिमाणां च सूत्राणां पठनेन विषयः भविष्यति स्पष्टः। सम्यक्। इति प्राणिवाचकेभ्यः तस्य तत्र तस्य अवयवः तस्य विकारः इत्यस्मिन् अर्थे उदाहृतवान्। इदानीम् अग्रे कथयति औषधेरुदाहरति इति। औषधिवाचकात् इदानीम् उदाहरति इत्यर्थः। किं तत्र मौर्वमिति एवं खलु। कथयति मूर्वा ओषधिविशेषः इति। कश्चन ओषधिविशेषः वर्तते मूर्वा। तस्याः अवयवः विकारः वा इति। नाम मूर्वायाः अवयवः विकारः वा इति। अत्र औत्सर्गिकः अण्। सम्यक् अत्र औत्सर्गिकः अण् एव भवति। मूर्वा अण् कस्मिन् अर्थे? तस्याः अवयवः तस्याः विकारः इत्यस्मिन् अर्थे वा। अणि सति मौर्वः इति रूपम् अस्माकं स्पष्टमेव, आदिवृद्धिः आलोपादिकञ्च कृत्वा। अग्रे कथयति
अनुदात्तादेश्च इति ऐ तु वक्ष्यमाणो न भवति। अनुदात्तादेश्च इति अग्रे वक्ष्यते। कुतः न भवति? तृणधान्यानां च द्व्यषाम् इत्याद्युदात्तत्वात्। नाम एकं फिट्सूत्रमेव प्रायः इदमपि। तृणधान्यानां च द्व्यषाम् इति तस्य आद्युदात्तत्वं विधीयते। कस्य शब्दस्य? मूर्वा शब्दस्य। अनुदात्तादेश्च इत्यस्य कृतौ अनुदात्तादिः कश्चन अपेक्षितः शब्दः तदैव अयं कर्तुं शक्नोति, नान्यथा। मूर्वा शब्दश्च तादृशः न, सः तु आद्युदात्तत्वं भजते। अतः आद्युदात्तत्वे सत्येव सति तत्र औत्सर्गिकः अण एव तत्र भवति, तस्य अवयवः तस्य विकारः इत्यस्मिन् अर्थे इति भावः। सम्यक्। अग्रे कथयति। वृक्षस्य उदाहरति। प्राणिवाचकेभ्यः जातम्, औषधिवाचकादपि जातं, वृक्षवाचकात् इदानीम् उदाहरति। पैप्पलं कथयति। पिप्पलः, अश्वत्थः। नाम अश्वत्थस्य नामान्तरं भवति किं? पिप्पलः इति। तस्य अवयवः विकारो वा इत्यर्थः। सम्यक्। एवं खलु। पिप्पलशब्दात् औत्सर्गिकः अण भवति। पिप्पल अण आदिवृद्धि। पैप्पल अकारलोपः। पैप्पल सुप्रत्ययः सस्य ऋत्विसर्गः पैप्पलः इति रूपं सिद्धं भवति। सम्यक्। अग्रे कथयति। लघावन्ते इति मध्योदात्तः पिप्पलशब्दः। तदेव लघावन्ते द्वयोश्च बफशो गुरुः इति सूत्रेण मध्योदात्तत्वम् अस्य भवति। कथयति। अनुदात्तादेश्च इति वक्ष्यमाणः अयभावे औत्सर्गिको न इति। मध्योदात्तः भवति। अतः अनुदात्तादेश्च इत्यनेन सूत्रेण वक्ष्यमाणः अण न वक्ष्यमाणः अयो भावे, वक्ष्यमाणः ऐ अत्र न भवति इति कृत्वा औत्सर्गिकः अण एव अत्र प्रवर्तते। नाम व्याख्याता तेषु सूत्रेषु बाध्यबाधकभावं पुरस्कृत्य इदं सर्वम् अस्माकं कृते बोधयन् अस्ति इत्यर्थः। अस्मिन् सूत्रे तावत् एतावानेव भवति विशेषः। इदानीम् अग्रिमं सूत्रं पठामः। अग्रिमं सूत्रं भवति बिल्वादिभ्योऽण् इति। तत्र प्रथमं पदं भवति बिल्वादिभ्यः इति। अण् इति द्वितीयं पदं भवति। एवं खलु। प्रकृतसूत्रं प्रति अवयवे च प्राण्यौषधिवृक्षेभ्यः इत्यस्मात् सूत्रात् अवयवे इत्यनुवर्तते। तस्य विकारः इत्यपि अनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च प्राग्दीव्यतोण् समर्थानां प्रथमाद्वा ये तत्सर्वमपि अनुवर्तते। सूत्रार्थः व्याख्यात्रा क्रियमाणः वर्तते। किं कथयति। येषु नाम बिल्वादिगणे पठिताः सन्ति ये शब्दाः, तेषु प्राण्यौषधिवृक्षेभ्यः अवयवे विकारे च प्राण्यौषधिवाचकाः ये सन्ति शब्दाः तेभ्यः प्राण्यौषधिवृक्षवाचकाः सन्ति ये शब्दाः तेभ्यः अवयवे विकारे च इतरेभ्यस्तु विकारे अण् स्यादित्यर्थः। अन्ये च ये शब्दाः तेभ्यस्तु विकारे एव तत्र अणप्रत्ययो भवति इति अर्थः। सम्यक्। के तर्हि तत्र शब्दाः पठिताः इति एकवारं ते अस्माभिः पठनीयाः। तत्र शब्दाः एवं बिल्व, व्रीहि, काण्ड, मुद्ग, मसूर, ततः गोधूम, इक्षु, वेणु, गवेधुका। एवं खलु। कर्पासी, पाटली, कर्कन्धू, कुटीर एते शब्दाः
अस्मिन् गणे पठिताः वर्तन्ते। आम्, एतेनापि वक्ष्यन्ते व्याख्यात्रा, अस्मद्व्याख्यात्रा अपि वक्ष्यन्ते, एते गणः पठिष्यते। अस्तु, ततः पूर्वं किं कथयन्नस्ति तत् पश्यामः। बैल्वमिति तत्र एकमेव उदाहरणं दत्तं खलु, बैल्वं कथयति, बिल्वस्य अवयवः विकारो वा, एवं खलु। इत्यस्मिन् अर्थे तस्य विकारः नैव, बिल्वादिभ्योऽण् इत्यनेन सूत्रेण तत्र अण् इति प्रत्ययः भवति। सम्यक्। तदेव अनुदात्तादेश्च इत्यादीनां सूत्राणां बाधनार्थम् अयम् अण् आरब्धः, कदाचित् वदेत् अग्रे वदिष्यति। अतः बिल्व अण् आदिवृद्धि, बैल्व अ अकारलोपः, बैल्व अ बैल्व, सु अं पूर्वरूपादिकं विधाय बैल्वम् इति रूपं सिद्धं भवति। सम्यक्। अग्रे कथयति, बिल्व व्रीहि काण्ड मुद्ग मसूर गोधूम इक्षु वेणु गवेधुक कर्पासि पाटली कृगन्धु कुटीर। कटीर इति मम पुस्तके पाठः दृश्यते अन्त्यस्य शब्दस्य, परन्तु अन्यत्र कुटीर इत्यपि दृश्यते। अतः तत्र पाठभेदं दृष्ट्वा निर्णयः कर्तव्यः, कटीर वा कुटीर वा। प्रायः कुटीर इत्येव स्यात्, अन्यत्र पुस्तकेषु कुटीर इत्येव दृश्यमानः वर्तते पाठः। कथयति, तत्र गवेधुकस्य कोपधाच्च इत्यणि प्राप्ते मयटो बाधनार्थमिह पाठः इति। गोपधाच्च इत्यनेन अण् प्राप्त, तेनैव अण् सिद्धः भवति। क्व गवेधुक इति शब्दः कुतः, सः शब्दः कोपधः अस्ति खलु, अतः तदेनैव अणि सिद्धे मयटो बाधनार्थं, नाम तत्र मयट् प्राप्तः भवति। प्रायः अग्रे सूत्रं पठिष्ये, मयड् वैतयोर्भाषायां भक्ष्याच्छादनयोः, तस्य मयटः अपि बाधनार्थम् इदं अस्मिन् गणे अस्य पाठः कृतः गवेधुक इति शब्दस्य। अन्ततः अणेव अत्र भवतु इति एतदर्थम्। अग्रे कथयति, इतरेषां तु, नाम अन्ये गवेधुक इति शब्दभिन्नाः शब्दाः ये अत्र पठिताः, तेषां तु अनुदात्तादेश्च इति अयः बाधनार्थम् इति कौस्तुभे विस्तरः। अनुदात्तादेश इत्यनेन अयि प्राप्तः भवति, तस्य बाधनाय अत्र अण् उच्यते, अथवा प्रकृतगणे अण् प्रत्ययार्थं तेषां शब्दानां पाठः क्रियते इति कौस्तुभे विस्तरः, नाम कौस्तुभग्रन्थे अयं विषयः विस्तरेण उक्तः वर्तते इत्यर्थः। इति एतावान् विशेषः अस्मिन् सूत्रे भवति, कोपधाच्च इत्यत्र। नैव बिल्वादिभ्योऽण् इत्यत्र अग्रिमं सूत्रं तु पठनीयम् अधुना। किं तद्, कोपधाच्च इति। कोपधाच्च इत्यस्मिन् सूत्रे तत्र द्वे पदे स्तः, कोपधात् इति एकं, च इत्यपरम्। कः उपधायस्य अथवा ककारः उपधायस्य सः कोपधः, अथवा यस्य तत् कोपधं, तस्मात् कोपधात् शब्दस्वरूपात् इत्यर्थः, अथवा कोपधात् शब्दात् अथवा कोपधात् प्रातिपदिकात् वा इति वा विशेष्यपदम् अध्याहार्यम्। सम्यक्। च इति अव्ययपदं भवति। अत्र बिल्वकादिभ्योऽण् इत्यस्मात् सूत्रात् अण् इत्यनुवर्तते। अवयवे च प्राण्यौषधिवृक्षेभ्यः इत्यस्मात् अवयवे तस्य विकारः इति च सूत्रम् अनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च प्राग्दीव्यतोऽण् समर्थानां प्रथमाद्वा एतत् सर्वमपि प्रकृते लभ्यते। सम्यक्। ततः तत्र उच्यते अग्रे किम्, अणिति शेषः, प्रकृते अण् इति शेषः अस्ति। कथयति,
तत्र प्राण्यौषधिवृक्षेभ्यः अवयवे विकारे च इतरेभ्यस्तु विकारे एव। नाम कोपदेषु अपि शब्देषु ये तावत् प्राणिवाचकाः औषधिवाचकाः वृक्षवाचकाश्च वर्तन्ते तेभ्यस्तु अवयवे विकारे च एव, अवयवार्थे विकारार्थे च एव प्रत्ययो भवति। ये तावत् प्राण्यौषधिवृक्षवाचकाः न वर्तन्ते तेभ्यस्तु विकारे एव भवति इति विवेकः इति सूत्रस्य अर्थः। उदाहरणं तत्र मूले पश्यामश्चेत् तत्र उदाहरणं दत्तं तर्कुतार्कवम् इति। तत्र कथयति तर्कुति प्रकृतिनिर्देशः। मूले तर्कु इति उक्तं खलु, नाम प्रकृतेः निर्देशार्थं तथा शब्दः प्रयुक्तः सः। उच्यते तर्कुर्नाम वृक्षविशेषः। कश्चन वृक्षविशेषो वर्तते, तस्य नाम तर्कुः इति। तस्यावयवो विकारो वा इत्यर्थः। इत्यर्थे तार्कवम् इति रूपं सिद्धं भवति इत्यर्थः। कथयति ओरङ् इत्यस्यापवादः अण्, नाम गोवधः इत्यनेन सूत्रेण प्रकृते अणेव भवति इति। ओरञ् इत्यनेन सूत्रेण ऐ प्राप्यमाणः आसीत्, परन्तु अणेव भवति। स्वरे भेदः अणि अञ्च। अञ्चेत् निदाश्रितस्वरः प्रवर्तेत, अण चेत् निदाश्रितस्वरः न प्रवर्तेत, एवं खलु। तर्हि तत्र अनुदात्तादेश्च तदेव इत्यनेन यः तत्र ऐं प्राप्तः भवति तमयं प्रबाध्य अण एषः प्रवर्तते। अतः तर्कु अण गुणः और गुणः तर्को तर्कव आदिवृद्धिः तार्कव तार्कव सुप्रत्ययः अं पूर्वरूपादिकं विधाय तार्कवम् इति रूपं तत्र भवति सिद्धं। सम्यक्। अग्रे कथयति तित्तिडिकशब्दः कोपदः शब्दः। तर्कु इति शब्दोऽपि कोपदः खलु। अन्यः कोपदः शब्दः गृहीतः तित्तिडिका इति। तित्तिडीका इति शब्दः, डी इत्यत्र दीर्घः ईकारः वर्तते। तित्तिडीका कथयति तित्तिडीकशब्दः लघावन्ते इति मध्योदात्तः। पूर्वं फिट्सूत्रं पठितं खलु, स्मृतं खलु। लघावन्ते द्वयोश्च बफशो गुरुः इति फिट्सूत्रेण अस्य मध्योदात्तत्वं वर्तते, एवं खलु। तर्हि तदेव तित्तिडीकस्य अवयवः विकारो वा इत्यस्मिन् अर्थे प्रकृते अनुदात्तादेश्च इत्यनेन ऐं प्राप्तः भवति। आम्, तर्कु इत्यत्र तु ओरञ् इत्यनेन ऐं प्राप्तः भवति। तित्तिडीक इत्यत्र अनुदात्तादेश्च इत्यनेन ऐं प्राप्तः भवति। तमयं प्रबाध्यापि प्रकृते अणेव भवतु इत्यर्थं कोपधाच्च इत्युच्यते। अतः प्रकृते तित्तडीक अण तैत्तडीक अलोपः तैत्तडीक सुप्रत्ययः सस्य ऋत्विसर्गे सति तैत्तडीकः इति रूपं भवति तत्र सिद्धं। सम्यक्। इति एतत् सूत्रगतः एतावान् विशेषो भवति। अग्रिमं सूत्रं भवति त्रपुजतुनो शुकु इति। सूत्रे द्वे पदे स्तः। त्रपुजतुनोः इत्येकं पदं, षष्ठीविभक्तेः द्विवचनान्तमिदं पदं भवति। शुक् इति प्रथमान्तं भवति। सम्यक्। तत्र त्रपुजतुनोः इत्यत्र कथं विग्रहः चेत् त्रपुच जतुच त्रपुजतुनी तयोः त्रपुजतुनोः नपुंसकलिङ्गे वर्तते। वस्तुनोः इति भवति खलु, तद्वत्। शुकु
प्रकृतसूत्रं प्रति बिल्वादिभ्यो इत्यस्मात् अणित्यनुवर्तते, तस्य विकारः इति अनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च प्राग्दीव्यतो समर्थानां प्रथमाद्वा एतत् सर्वमपि अनुवर्तते। तत्र उदाह्रियते त्रापुषं जातुषम् इति। युगपद्विग्रहं कथयति त्रपुणो जतुनश्च विकारः इत्यर्थः। तर्हि त्रपुशब्दात् अणप्रत्ययः, त्रपु इत्यस्य शब्दस्य च षुगागमोऽपि, शुक् शुक् सः कित् वर्तते, ष इति अवशिष्यते। अतः कस्य उक्तः त्रपु अपि च जतु इत्यनयोः शब्दयोः उक्तः अयं षुगागमः। अतः शुकः ष अवशिष्यते, सः अन्तावयवः भवति। त्रपु अण् इत्यवस्थायां षुगागमे च सति त्रपुष अण् आदिवृद्धिः त्रापूष त्रापूष सु अं पूर्वरूपं त्रापुषम्। एवमेव जतु अण् षुगागमः जतुष अण् जतुष अण् आदिवृद्धिः जातुष जातुष सु अं पूर्वरूपादिकञ्च विधाय जातुषम् इति रूपं तत्र भवति सिद्धम्। इति एतावान् विशेषः अस्मिन् सूत्रे वर्तते। अग्रिमं सूत्रं पश्यन्तु। सूत्रमस्ति ओरैन्। सूत्रे द्वे पदे स्तः। ओः पञ्चमी विभक्तेः एकवचनान्तम् अस्ति। ऐ ऐ इति प्रथमान्तं वर्तते। प्रकृतसूत्रं प्रति अवयवे च प्राण्यौषधिवृक्षेभ्यः इत्यस्मात् अवयवे तस्य विकारः इत्यस्मात् इति समग्रमपि सूत्रं। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इति एतत् सर्वमपि अत्र अनुवर्तते। सम्यक्। तत्र कथयति व्याख्याता उवर्णात् ऐं स्यादित्यर्थः। उवर्णात् अर्थात् उकारान्तात् शब्दात् ऐं प्रत्ययो भवति। तत्र कथयति प्राण्यौषधिवृक्षेभ्यः अवयवे विकारे च, नाम तादृशाः उवर्णान्ताः शब्दाः ये प्राणिवाचकाः औषधिवाचकाः वृक्षवाचकाश्च ये सन्ति तेभ्यस्तु अर्थद्वये अवयवार्थेऽपि विकारार्थेऽपि तदितरे ये वर्तन्ते तेभ्यस्तु विकारार्थे प्रत्ययः तत्र नाम ऐ इति प्रत्ययो भवति इत्यर्थः। सम्यक्। तत्र उदाह्रियते दैवदारवम् भाद्रदारवम्। उभयोरपि विग्रहं युगपत् कथयति किं देवदारोर्भद्रदारोः च अवयवः विकारो वा इत्यर्थः। तर्हि देवदारु अण् भद्रदारु अण् ओर्गुणः अवादेशः उभयत्रापि आदिवृद्धिः दैवदारव दैवदारव भाद्रदारव भाद्रदारव ततः सु तस्य स्थाने अं पूर्वरूपादिकं विधाय दैवदारवं भाद्रदारवम् इति रूपद्वयम् अत्र सिद्धं भवति। सम्यक्। अग्रे कथयति पीतद्रवर्थानाम् इत्याद्युदात्तौ एतौ। इदमपि फिट् सूत्रमेव स्यात्। एतेन आद्युदात्तत्वम् अनयोः द्वयोः शब्दयोः भवति। ततश्च कथयति अनुदात्तादेश्च इत्यनेन गतार्थता न, अनुदात्तादेश्च इत्यनेन एव अत्र ऐं स्यात् इति न, अतः एव ओरञ् इति सूत्रं पृथक्तया अपेक्षितम् इति स्पष्टः विषयः कृतः। सम्यक्। प्रथमे पाठे तावत् एतावतः एव विषयान् वयं सद्यः पठन्तः स्मः। इतः अग्रे अग्रिमं सूत्रमादाय अनुदात्तादेश्च इत्यतः आरभ्य अग्रिमे पाठे वयम् उपस्थिताः भविष्यामः। तत्र तद्धितेषु प्राग्दीव्यतीयप्रकरणस्यास्य एषः प्रथमः पाठः सम्पन्नतां गतः।
मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः।